ओम नमः शिवाय। अनंत चतुर्दशी के इस पावन पर्व पर भगवान विष्णु के अनंत स्वरूप का स्मरण जीवन से सारे संकट और पापों का अंत करता है। जो श्रद्धा से अनंत पद्मनाभ का यह स्तोत्र सुनता है, उसे धन, सुख, शांति और मोक्ष की कृपा सहज प्राप्त होती है। आइए अनंत भगवान की भक्ति में डूबकर इस दिव्य स्तोत्र का श्रवण करें और अपने कुल पितृ दोष, रोग, शोक और संकटों से मुक्ति पाएं। अथ श्री अनंत पद्मनाभ रक्षा स्तोत्रम्। अनंत शयनं देवं पद्मनाभं सनातनं भजाम्यहं सदा भक्त्या सहि सर्वार्थ साधकः। नारायणं जगन्नाथं जगत्कारण कारणं अनंतं परमं शांतं प्रपद्ये शरणं हरिं। पद्मगर्भं महायोगं योगिनां परमं गतिं भजामि परमेशानं सर्वलोकैकनाथकम्। अनन्तवक्त्रसंयुक्तम् अनन्तशक्तिसंयुतं ध्यानस्थं हृदये नित्यं पातु मां पद्मलोचनः। सत्यधर्मप्रणेतारं सत्यसङ्कल्पमव्ययं सत्यरूपं महाविष्णुं प्रणमामि सनातनम्। अनन्तनामनामाधारम् अनन्तभवभेषजम् अनन्तं भक्तिनिष्ठं तं नमामि पुरुषोत्तमं। सर्वपापहरं विष्णुं सर्वदुःखनिवारणं सर्वरोगहरं देवं ध्यायामि परमेश्वरं। पद्मनाभं जगन्नाथं सर्वलोकपतिः पतिं भजामि भक्तिसंयुक्तो मामुद्धृत्य दयां कुरु। अनन्तश्रीधरं देवं अनन्तकरुणानिधिं अनन्तसुखदं विष्णुं प्रणमामि पुनः पुनः। भक्तानुग्रहकर्तारं भक्तवत्सलमच्युतं भक्तपालनतत्पारं नमामि पुरुषोत्तमम्। अनन्तरूपमव्यक्तम् अनन्तगुणसागरम् अनन्तभवसंसार नाशकं शरणं मम। अनन्तवासुदेवं तं अनन्तबलसंयुतं अनन्तध्यानयोगेन भजामि पुरुषोत्तमं। शङ्खचक्रगदापद्मा धारिणं वरदं विभुं नमामि देवदेवेशं विष्णुं नित्यम् अनन्तकम्। अनन्तचतुर्दश्यां च यः पठे स्तोत्रमुत्तमं सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। अनन्तशयनं देवं पद्मनाभं सनातनं भजाम्यहं सदा भक्त्या सहि सर्वार्थसाधकः। नारायणं जगन्नाथं जगत्कारणकारणं अनन्तं परमं शान्तं प्रपद्ये शरणं हरिं। पद्मगर्भं महायोगं योगिनां परमं गतिं भजामि परमेशानं सर्वलोकैकनाथकम्। अनन्तवक्त्रसंयुक्तं अनन्तशक्तिसंयुतं ध्यानस्थं हृदये नित्यं पातु मां पद्मलोचनः। सत्यधर्मप्रणेतारं सत्यसङ्कल्पमव्ययं सत्यरूपं महाविष्णुं प्रणमामि सनातनम्। अनन्तनामनामाधारम् अनन्तभवभेषजम् अनन्तं भक्तिनिष्ठं तं नमामि पुरुषोत्तमं। सर्वपापहरं विष्णुं सर्वदुःखनिवारणं सर्वरोगहरं देवं ध्यायामि परमेश्वरं। पद्मनाभं जगन्नाथं सर्वलोकपतिः पतिं भजामि भक्तिसंयुक्तो मामुद्धृत्य दयां कुरु।
अनन्तश्रीधरं देवम् अनन्तकरुणानिधिम् अनन्तसुखदं विष्णुं प्रणमामि पुनः पुनः। भक्तानुग्रहकर्तारं भक्तवत्सलमच्युतं भक्तपालनतत्पारं नमामि पुरुषोत्तमम्। अनन्तरूपमव्यक्तम् अनन्तगुणसागरम् अनन्तभवसंसार नाशकं शरणं मम। अनन्तवासुदेवं तम् अनन्तबलसंयुतम् अनन्तध्यानयोगेन भजामि पुरुषोत्तमम्। शङ्खचक्रगदापद्मा धारिणं वरदं विभुं नमामि देवदेवेशं विष्णुं नित्यम् अनन्तकम्। अनन्तचतुर्दश्यां च यः पठे स्तोत्रमोत्तमं सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। अनन्तशयनं देवं पद्मनाभं सनातनं भजाम्यहं सदा भक्त्या स हि सर्वार्थसाधकः। नारायणं जगन्नाथं जगत्कारणकारणम् अनन्तं परमं शान्तं प्रपद्ये शरणं हरिं। पद्मगर्भं महायोगं योगिनां परमं गतिं भजामि परमेशानं सर्वलोकैकनाथकम्। अनन्तवक्त्रसंयुक्तम् अनन्तशक्तिसंयुतं ध्यानस्थं हृदये नित्यं पातु मां पद्मलोचनः। सत्यधर्मप्रणेतारं सत्यसङ्कल्पमव्ययं सत्यरूपं महाविष्णुं प्रणमामि सनातनम्। अनन्तनामनामाधारम् अनन्तभवभेषजम् अनन्तं भक्तिनिष्ठं तं नमामि पुरुषोत्तमम्। सर्वपापहरं विष्णुं सर्वदुःखनिवारणं सर्वरोगहरं देवं ध्यायामि परमेश्वरं। पद्मनाभं जगन्नाथं सर्वलोकपतिः पतिं भजामि भक्तिसंयुक्तो मामुद्धृत्य दयां कुरु। अनन्तश्रीधरं देवम् अनन्तकरुणानिधिम् अनन्तसुखदं विष्णुं प्रणमामि पुनः पुनः। भक्तानुग्रहकर्तारं भक्तवत्सलमच्युतं भक्तपालनतत्पारं नमामि पुरुषोत्तमम्। अनन्तरूपमव्यक्तम् अनन्तगुणसागरम् अनन्तभवसंसार नाशकं शरणं मम। अनन्तवासुदेवं तम् अनन्तबलसंयुतम् अनन्तध्यानयोगेन भजामि पुरुषोत्तमम्। शङ्खचक्रगदापद्मा धारिणं वरदं विभुं नमामि देवदेवेशं विष्णुं नित्यम् अनन्तकम्। अनन्तचतुर्दश्यां च यः पठे स्तोत्रमोत्तमं सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। अनन्तशयनं देवं पद्मनाभं सनातनं भजाम्यहं सदा भक्त्या स हि सर्वार्थसाधकः। नारायणं जगन्नाथं जगत्कारणकारणम् अनन्तं परमं शान्तं प्रपद्ये शरणं हरिं। पद्मगर्भं महायोगं योगिनां परमं गतिं भजामि परमेशानं सर्वलोकैकनाथकम्। अनन्तवक्त्रसंयुक्तम् अनन्तशक्तिसंयुतं ध्यानस्थं हृदये नित्यं पातु मां पद्मलोचनः। सत्यधर्मप्रणेतारं सत्यसङ्कल्पमव्ययं सत्यरूपं महाविष्णुं प्रणमामि सनातनम्। अनन्तनामनामाधारम् अनन्तभवभेषजम् अनन्तं भक्तिनिष्ठं तं नमामि पुरुषोत्तमम्। सर्वपापहरं विष्णुं
सर्वदुःखनिवारणं सर्वरोगहरं देवं ध्यायामि परमेश्वरं पद्मनाभं जगन्नाथं सर्वलोकपतिः पतिं भजामि भक्तिसंयुक्तो मामुद्धृत्य दयां कुरु अनन्तश्रीधरं देवम् अनन्तकरुणानिधिम् अनन्तसुखदं विष्णुं प्रणमामि पुनः पुनः भक्तानुग्रहकर्तारं भक्तवत्सलमच्युतं भक्तपालनतत्पारं नमामि पुरुषोत्तमम् अनन्तरूपमव्यक्तम् अनन्तगुणसागरम् अनन्तभवसंसार नाशकं शरणं मम अनन्तवासुदेवं तं अनन्तबलसंयुतं अनन्तध्यानयोगेन भजामि पुरुषोत्तमं शङ्खचक्रगदापद्मा धारिणं वरदं विभुं नमामि देवदेवेशं विष्णुं नित्यम् अनन्तकम् अनन्तचतुर्दश्यां च यः पठे स्तोत्रमोत्तमं सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति अनन्तशयनं देवं पद्मनाभं सनातनं भजाम्यहं सदा भक्त्या स हि सर्वार्थसाधकः नारायणं जगन्नाथं जगत्कारणकारणम् अनन्तं परमं शान्तं प्रपद्ये शरणं हरिं पद्मगर्भं महायोगं योगिनां परमं गतिं भजामि परमेशानं सर्वलोकैकनाथकम् अनन्तवक्त्रसंयुक्तं अनन्तशक्तिसंयुतं ध्यानस्थं हृदये नित्यं पातु मां पद्मलोचनः सत्यधर्मप्रणेतारं सत्यसङ्कल्पमव्ययं सत्यरूपं महाविष्णुं प्रणमामि सनातनम् अनन्तनामनामाधारम् अनन्तभवभेषजम् अनन्तं भक्तिनिष्ठं तं नमामि पुरुषोत्तमं सर्वपापहरं विष्णुं सर्वदुःखनिवारणं सर्वरोगहरं देवं ध्यायामि परमेश्वरं पद्मनाभं जगन्नाथं सर्वलोकपतिः पतिं भजामि भक्तिसंयुक्तो मामुद्धृत्य दयां कुरु अनन्तश्रीधरं देवम् अनन्तकरुणानिधिम् अनन्तसुखदं विष्णुं प्रणमामि पुनः पुनः भक्तानुग्रहकर्तारं भक्तवत्सलमच्युतं भक्तपालनतत्पारं नमामि पुरुषोत्तमम् अनन्तरूपमव्यक्तम् अनन्तगुणसागरम् अनन्तभवसंसार नाशकं शरणं मम अनन्तवासुदेवं तं अनन्तबलसंयुतं अनन्तध्यानयोगेन भजामि पुरुषोत्तमं शङ्खचक्रगदापद्मा धारिणं वरदं विभुं नमामि देवदेवेशं विष्णुं नित्यम् अनन्तकम् अनन्तचतुर्दश्यां च यः पठे स्तोत्रमोत्तमं सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति अनन्तशयनं देवं पद्मनाभं सनातनं भजाम्यहं सदा भक्त्या स हि सर्वार्थसाधकः नारायणं जगन्नाथं जगत्कारणकारणम् अनन्तं परमं शान्तं प्रपद्ये शरणं हरिं पद्मगर्भं महायोगं योगिनां परमं गतिं भजामि परमेशानं सर्वलोकैकनाथकम् अनन्तवक्त्रसंयुक्तं अनन्तशक्तिसंयुतं ध्यानस्थं हृदये नित्यं पातु मां पद्मलोचनः सत्यधर्मप्रणेतारं सत्यसङ्कल्पमव्ययं
सत्यरूपं महाविष्णुं प्रणमामि सनातनम् अनन्तनामनामाधारम् अनन्तभवभेषजम् अनन्तं भक्तिनिष्ठं तं नमामि पुरुषोत्तमं सर्वपापहरं विष्णुं सर्वदुःखनिवारणं सर्वरोगहरं देवं ध्यायामि परमेश्वरं पद्मनाभं जगन्नाथं सर्वलोकपतिः पतिं भजामि भक्तिसंयुक्तो मामुद्धृत्य दयां कुरु अनन्तश्रीधरं देवम् अनन्तकरुणानिधिम् अनन्तसुखदं विष्णुं प्रणमामि पुनः पुनः भक्तानुग्रहकर्तारं भक्तवत्सलमच्युतं भक्तपालनतत्पारं नमामि पुरुषोत्तमम् अनन्तरूपमव्यक्तम् अनन्तगुणसागरम् अनन्तभवसंसार नाशकं शरणं मम अनन्तवासुदेवं तं अनन्तबलसंयुतं अनन्तध्यानयोगेन भजामि पुरुषोत्तमं शङ्खचक्रगदापद्मा धारिणं वरदं विभुं नमामि देवदेवेशं विष्णुं नित्यम् अनन्तकम् अनन्तचतुर्दश्यां च यः पठे स्तोत्रमुत्तमं सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति अनन्तशयनं देवं पद्मनाभं सनातनं भजाम्यहं सदा भक्त्या स हि सर्वार्थसाधकः नारायणं जगन्नाथं जगत्कारणकारणम् अनन्तं परमं शान्तं प्रपद्ये शरणं हरिं पद्मगर्भं महायोगं योगिनां परमं गतिं भजामि परमेशानं सर्वलोकैकनाथकम् अनन्तवक्त्रसंयुक्तम् अनन्तशक्तिसंयुतं ध्यानस्थं हृदये नित्यं पातु मां पद्मलोचनः सत्यधर्मप्रणेतारं सत्यसङ्कल्पमव्ययं सत्यरूपं महाविष्णुं प्रणमामि सनातनम् अनन्तनामनामाधारम् अनन्तभवभेषजम् अनन्तं भक्तिनिष्ठं तं नमामि पुरुषोत्तमं सर्वपापहरं विष्णुं सर्वदुःखनिवारणं सर्वरोगहरं देवं ध्यायामि परमेश्वरं पद्मनाभं जगन्नाथं सर्वलोकपतिः पतिं भजामि भक्तिसंयुक्तो मामुद्धृत्य दयां कुरु अनन्तश्रीधरं देवम् अनन्तकरुणानिधिम् अनन्तसुखदं विष्णुं प्रणमामि पुनः पुनः भक्तानुग्रहकर्तारं भक्तवत्सलमच्युतं भक्तपालनतत्पारं नमामि पुरुषोत्तमम् अनन्तरूपमव्यक्तम् अनन्तगुणसागरम् अनन्तभवसंसार नाशकं शरणं मम अनन्तवासुदेवं तं अनन्तबलसंयुतं अनन्तध्यानयोगेन भजामि पुरुषोत्तमं शङ्खचक्रगदापद्मा धारिणं वरदं विभुं नमामि देवदेवेशं विष्णुं नित्यम् अनन्तकम् अनन्तचतुर्दश्यां च यः पठे स्तोत्रमुत्तमं सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति अनन्तशयनं देवं पद्मनाभं सनातनं भजाम्यहं सदा भक्त्या स हि सर्वार्थसाधकः नारायणं जगन्नाथं जगत्कारणकारणम् अनन्तं परमं शान्तं प्रपद्ये शरणं हरिं पद्मगर्भं महायोगं योगिनां परमं गतिं भजामि परमेशानं
सर्वलोकैकनाथकम् अनन्तवक्त्रसंयुक्तम् अनन्तशक्तिसंयुतं ध्यानस्थं हृदये नित्यं पातु मां पद्मलोचनः सत्यधर्मप्रणेतारं सत्यसङ्कल्पमव्ययं सत्यरूपं महाविष्णुं प्रणमामि सनातनम् अनन्तनामनामाधारम् अनन्तभवभेषजम् अनन्तं भक्तिनिष्ठं तं नमामि पुरुषोत्तमं सर्वपापहरं विष्णुं सर्वदुःखनिवारणं सर्वरोगहरं देवं ध्यायामि परमेश्वरं पद्मनाभं जगन्नाथं सर्वलोकपतिः पतिं भजामि भक्तिसंयुक्तो मामुद्धृत्य दयां कुरु अनन्तश्रीधरं देवम् अनन्तकरुणानिधिम् अनन्तसुखदं विष्णुं प्रणमामि पुनः पुनः भक्तानुग्रहकर्तारं भक्तवत्सलमच्युतं भक्तपालनतत्पारं नमामि पुरुषोत्तमम् अनन्तरूपमव्यक्तम् अनन्तगुणसागरम् अनन्तभवसंसार नाशकं शरणं मम अनन्तवासुदेवं तं अनन्तबलसंयुतं अनन्तध्यानयोगेन भजामि पुरुषोत्तमं शङ्खचक्रगदापद्मा धारिणं वरदं विभुं नमामि देवदेवेशं विष्णुं नित्यम् अनन्तकम् अनन्तचतुर्दश्यां च यः पठे स्तोत्रमुत्तमं सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति अनन्तशयनं देवं पद्मनाभं सनातनं भजाम्यहं सदा भक्त्या स हि सर्वार्थसाधकः नारायणं जगन्नाथं जगत्कारणकारणम् अनन्तं परमं शान्तं प्रपद्ये शरणं हरिं पद्मगर्भं महायोगं योगिनां परमं गतिं भजामि परमेशानं सर्वलोकैकनाथकम् अनन्तवक्त्रसंयुक्तम् अनन्तशक्तिसंयुतं ध्यानस्थं हृदये नित्यं पातु मां पद्मलोचनः सत्यधर्मप्रणेतारं सत्यसङ्कल्पमव्ययं सत्यरूपं महाविष्णुं प्रणमामि सनातनम् अनन्तनामनामाधारम् अनन्तभवभेषजम् अनन्तं भक्तिनिष्ठं तं नमामि पुरुषोत्तमं सर्वपापहरं विष्णुं सर्वदुःखनिवारणं सर्वरोगहरं देवं ध्यायामि परमेश्वरं पद्मनाभं जगन्नाथं सर्वलोकपतिः पतिं भजामि भक्तिसंयुक्तो मामुद्धृत्य दयां कुरु अनन्तश्रीधरं देवम् अनन्तकरुणानिधिम् अनन्तसुखदं विष्णुं प्रणमामि पुनः पुनः भक्तानुग्रहकर्तारं भक्तवत्सलमच्युतं भक्तपालनतत्पारं नमामि पुरुषोत्तमम् अनन्तरूपमव्यक्तम् अनन्तगुणसागरम् अनन्तभवसंसार नाशकं शरणं मम अनन्तवासुदेवं तं अनन्तबलसंयुतं अनन्तध्यानयोगेन भजामि पुरुषोत्तमं शङ्खचक्रगदापद्मा धारिणं वरदं विभुं नमामि देवदेवेशं विष्णुं नित्यम् अनन्तकम् अनन्तचतुर्दश्यां च यः पठे स्तोत्रमुत्तमं सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति अनन्तशयनं देवं पद्मनाभं सनातनं भजाम्यहं सदा भक्त्या स हि सर्वार्थसाधकः
नारायणं जगन्नाथं जगत्कारणकारणम् अनन्तं परमं शान्तं प्रपद्ये शरणं हरिं पद्मगर्भं महायोगं योगिनां परमं गतिं भजामि परमेशानं सर्वलोकैकनाथकम् अनन्तवक्त्रसंयुक्तं अनन्तशक्तिसंयुतं ध्यानस्थं हृदये नित्यं पातु मां पद्मलोचनः सत्यधर्मप्रणेतारं सत्यसङ्कल्पमव्ययं सत्यरूपं महाविष्णुं प्रणमामि सनातनम् अनन्तनामनामाधारम् अनन्तभवभेषजम् अनन्तं भक्तिनिष्ठं तं नमामि पुरुषोत्तमं सर्वपापहरं विष्णुं सर्वदुःखनिवारणं सर्वरोगहरं देवं ध्यायामि परमेश्वरं पद्मनाभं जगन्नाथं सर्वलोकपतिः पतिं भजामि भक्तिसंयुक्तो मामुद्धृत्य दयां कुरु अनन्तश्रीधरं देवम् अनन्तकरुणानिधिम् अनन्तसुखदं विष्णुं प्रणमामि पुनः पुनः भक्तानुग्रहकर्तारं भक्तवत्सलमच्युतं भक्तपालनतत्पारं नमामि पुरुषोत्तमम् अनन्तरूपमव्यक्तम् अनन्तगुणसागरम् अनन्तभवसंसार नाशकं शरणं मम अनन्तवासुदेवं तम् अनन्तबलसंयुतं अनन्तध्यानयोगेन भजामि पुरुषोत्तमं शङ्खचक्रगदापद्मा धारिणं वरदं विभुं नमामि देवदेवेशं विष्णुं नित्यम् अनन्तकम् अनन्तचतुर्दश्यां च यः पठे स्तोत्रमुत्तमं सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति अनन्तशयनं देवं पद्मनाभं सनातनं भजाम्यहं सदा भक्त्या स हि सर्वार्थसाधकः नारायणं जगन्नाथं जगत्कारणकारणम् अनन्तं परमं शान्तं प्रपद्ये शरणं हरिं पद्मगर्भं महायोगं योगिनां परमं गतिं भजामि परमेशानं सर्वलोकैकनाथकम् अनन्तवक्त्रसंयुक्तं अनन्तशक्तिसंयुतं ध्यानस्थं हृदये नित्यं पातु मां पद्मलोचनः सत्यधर्मप्रणेतारं सत्यसङ्कल्पमव्ययं सत्यरूपं महाविष्णुं प्रणमामि सनातनम् अनन्तनामनामाधारम् अनन्तभवभेषजम् अनन्तं भक्तिनिष्ठं तं नमामि पुरुषोत्तमं सर्वपापहरं विष्णुं सर्वदुःखनिवारणं सर्वरोगहरं देवं ध्यायामि परमेश्वरं पद्मनाभं जगन्नाथं सर्वलोकपतिः पतिं भजामि भक्तिसंयुक्तो मामुद्धृत्य दयां कुरु अनन्तश्रीधरं देवम् अनन्तकरुणानिधिम् अनन्तसुखदं विष्णुं प्रणमामि पुनः पुनः भक्तानुग्रहकर्तारं भक्तवत्सलमच्युतं भक्तपालनतत्पारं नमामि पुरुषोत्तमम् अनन्तरूपमव्यक्तम् अनन्तगुणसागरम् अनन्तभवसंसार नाशकं शरणं मम अनन्तवासुदेवं तम् अनन्तबलसंयुतम् अनन्तध्यानयोगेन भजामि पुरुषोत्तमं शङ्खचक्रगदापद्मा धारिणं वरदं विभुं नमामि देवदेवेशं विष्णुं नित्यम् अनन्तकम् अनन्तचतुर्दश्यां च
यः पठे स्तोत्रमोत्तमं सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। श्री अनन्तपद्मनाभरक्षा स्तोत्रम् श्री अनन्तदेवार्पणमस्तु।